वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत् संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदापो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्सुवरो ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो महाकाली महालक्ष्मी महासरस्वती जगदम्बा स्वरूपिणी श्री कन्यका परमेश्वरी देवतायै नमो नमः दिव्य चरणारविन्दयोः भक्त्या समर्पिता वेदोक्त सुवर्ण दिव्य मंत्र पुष्पांजलिं समर्पयामि अंदरू మీ హృదయాన్ని తగలండి చెప్పండి అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష పరమేశ్వరి అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోయం ఇతి మాం మత్వా క్షమస్వ పరమేశ్వరి మంత్రహీనం క్రియాహీనం భక్తిహీనం జగదీశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తుతే అనేన वर्षे प्रयुक्ता वैशाख शुद्ध दशमी महापर्वणि वासवी जयंती महोत्सवा शुभकर्मणि अद्य दिनेन प्रातःकाल नगर संकीर्तन सहिता ललिता सहस्रनाम होम वासवी अष्टोत्तर पूजा समस्त विधा पूजा फलम श्री महाकाली श्री महालक्ष्मी श्री महासरस्वती जगदम्बा स्वरूपिणी पेनुगొండ निवासिनी नूटाइब्बंडु गोत्र अधिष्ठानी आर्यवैश्य कुल देवता श्री कन्यका परमेश्वरी दिव्य चरण अरविंद अर्पणम् अस्तु मम सर्व अपराधं क्षम्यता